सौराष्ट्रसुन्दरं सोमनाथेश्वरं श्रीशैलमन्दिरं श्रीमल्लिकार्जुनम् उज्जयिनिपुरमहाकालेश्वरं वैद्यनाथेश्वरं महाभीमेश्वरम् अमरलिङ्गेश्वरं वामलिङ्गेश्वरं काशीविश्वेश्वरं परं त्र्यम्बकादीश्वरं नागलिङ्गेश्वरं श्री केदारलिङ्गेश्वरम्। अग्निलिङ्गात्मकं ज्योतिर्लिङ्गात्मकं वायुलिङ्गात्मकम् आत्मलिङ्गात्मकम् अखिललिङ्गात्मकम् अग्निसोमात्मकम् अनादिम् अमेयम् अजेयम् अचिन्त्यम् अमोघम् अपूर्वम् अनन्तम् अखण्डम्। अनादिम् अमेयम् अजेयम् अचिन्त्यम् अनन्तम् अमोघम् अनन्तम् अखण्डं धर्मस्थलक्षेत्रवरपरं ज्योतिम् धर्मस्थलक्षेत्रवरपरं ज्योतिम् धर्मस्थलक्षेत्रवरपरं ज्योतिम्। नमः सोमाय च सौम्याय च भव्याय च भाग्याय च शान्त्याय च सौर्याय च योगाय च भोगाय च कालाय च कान्त्याय च रम्याय च गम्याय च ईशाय च श्रीशाय च सर्वाय च सर्वाय च।